ॐ श्री गणेशाय नमः। अथ श्री नारायणी स्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्ख्यपदक्रमोपनिषदैर्गायन्ति यं सामगा। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यशान्तं न विदुः सुरासुरगणा। देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः। फूलेन्दीवरकान्तिमिन्दुवदनं बर्हावतंसप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे। शशङ्खचक्रं सकिरीटकुण्डलं सपेतवस्त्रं शरशीरुहेक्षणं सहारवक्षःस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं
विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्ख्यपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनं बर्हावतंसप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे शशङ्खचक्रं शकिरीटकुण्डलं सपेतवस्त्रं शरशीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्यानगम्यं
वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणं जटायुमरणम् सुग्रीव सम्भाषणम् वाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनम् पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनम् मायापूतन जीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदन कौरवादिहननम् कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितम् श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनं बर्हावतंसप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरं सुन्दरम् गोपीनां नयनोत्पलार्चिततनुम् गोगोपसङ्घावृतम् गोविन्दं कलवेणुनादनपरम् दिव्याङ्गभूषं भजे शशङ्खचक्रम् सकिरीटकुण्डलम् सपेतवस्त्रम् शरशीरुहेक्षणम् सहारवक्षस्थलकौस्तुभं श्रियम् नमामि विष्णुम् शिरसा चतुर्भुजम्। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः
वेदैः साङ्ख्यपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निर्दलनम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननम् गोपीगृहे वर्धनम् मायापूतन जीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदन कौरवादिहननम् कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितम् श्रीकृष्णलीलामृतम्। कस्तूरीतिलकम् ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकम् करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितम् कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनम् बर्हावतंसप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरम् सुन्दरम् गोपीनां नयनोत्पलार्चिततनुम् गोगोपसङ्घावृतम् गोविन्दम् कलवेणुनादनपरम् दिव्याङ्गभूषं भजे शशङ्खचक्रम् शकिरीटकुण्डलम् सपेतवस्त्रम् शरशीरुहेक्षणम् सहारवक्षस्थलकौस्तुभम् श्रियम् नमामि विष्णुम् शिरसा चतुर्भुजम्। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणम् त्वमेव त्वमेव सर्वम् मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने। शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिविर्ध्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम्। यम् ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्ख्यपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो
यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निर्दलनम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननम् गोपीगृहे वर्धनम् मायापूतन जीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदन कौरवादिहननम् कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितम् श्रीकृष्णलीलामृतम्। कस्तूरीतिलकम् ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकम् करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनम् सुललितम् कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनम् बर्हावतंसप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरम् सुन्दरम् गोपीनाम् नयनोत्पलार्चिततनुम् गोगोपसङ्घावृतम् गोविन्दम् कलवेणुनादनपरम् दिव्याङ्गभूषम् भजे शशङ्खचक्रम् शकिरीटकुण्डलम् सपेतवस्त्रम् शरशीरुहेक्षणम् सहारवक्षःस्थलकौस्तुभम् श्रियम् नमामि विष्णुम् शिरसा चतुर्भुजम्। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणम् त्वमेव त्वमेव सर्वम् मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने। शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिविर्ध्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम्। यम् ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्कपदक्रमोपनिषदैर्गायन्ति यम् सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यम् योगिनो यस्यान्तम् न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव
गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निर्दलनम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननम् गोपीगृहे वर्धनम् मायापूतन जीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदन कौरवादिहननम् कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितम् श्रीकृष्णलीलामृतम्। कस्तूरीतिलकम् ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकम् करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनम् सुललितम् कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनम् बर्हावतंसप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरम् सुन्दरम् गोपीनाम् नयनोत्पलार्चिततनुम् गोगोपसङ्घावृतम् गोविन्दम् कलवेणुनादनपरम् दिव्याङ्गभूषम् भजे शशङ्खचक्रम् शकिरीटकुण्डलम् सपेतवस्त्रम् शरशीरुहेक्षणम् सहारवक्षःस्थलकौस्तुभम् श्रियम् नमामि विष्णुम् शिरसा चतुर्भुजम्। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणम् त्वमेव त्वमेव सर्वम् मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने। शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिविरध्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम्। यम् ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्कपदक्रमोपनिषदैर्गायन्ति यम् सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यम् योगिनो यशान्तम् न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते
वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् वाली निर्दलनम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननम् गोपीगृहे वर्धनम् मायापूतनजीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदनकौरवादिहननम् कुन्तीसुतापालनम् एतत् श्रीमद्भागवतपुराणकथितम् श्रीकृष्णलीलामृतम्। कस्तूरीतिलकम् ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकम् करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनम् सुललितम् कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनम् बर्हावतंसप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरम् सुन्दरम् गोपीनाम् नयनोत्पलार्चिततनुम् गोगोपसङ्घावृतम् गोविन्दम् कलवेणुनादनपरम् दिव्याङ्गभूषम् भजे शशङ्खचक्रम् सकिरीटकुण्डलम् सपेतवस्त्रम् शरशीरुहेक्षणम् सहारवक्षःस्थलकौस्तुभम् श्रियम् नमामि विष्णुम् शिरसा चतुर्भुजम्। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणम् त्वमेव त्वमेव सर्वम् मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने। शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिविरध्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम्। यम् ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्ख्यपदक्रमोपनिषदैर्गायन्ति यम् सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यम् योगिनो यशान्तम् न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनम् हत्वा मृगम् काञ्चनम् वैदेही
हरणं जटायुमरणं सुग्रीवसम्भाषणं वाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद् रावणकुम्भकर्णहननम् एतद्धि रामायणम् आदौ देवकी गर्भजननं गोपीगृहे वर्धनम् मायापूतनजीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदनकौरवादिहननम् कुन्तीसुतापालनम् एतत् श्रीमद्भागवतपुराणकथितम् श्रीकृष्णलीलामृतम् कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनं बर्हावतंसप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे शशङ्खचक्रं सकिरीटकुण्डलं सपेतवस्त्रं शरशीरुहेक्षणम् सहारवक्षःस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजम् त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं वाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं
पश्चाद् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननम् गोपीगृहे वर्धनम् मायापूतनजीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदनकौरवादिहननम् कुन्तीसुतापालनम् एतत् श्रीमद्भागवतपुराणकथितम् श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितम् कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनम् बर्हावतंसप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरम् सुन्दरम् गोपीनां नयनोत्पलार्चिततनुम् गोगोपसङ्घावृतम् गोविन्दम् कलवेणुनादनपरम् दिव्याङ्गभूषं भजे शशङ्खचक्रम् सकिरीटकुण्डलम् सपेतवस्त्रम् शरशिरुहेक्षणम् सहारवक्षस्थलकौस्तुभं श्रियम् नमामि विष्णुम् शिरसा चतुर्भुजम् त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणम् त्वमेव त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्ख्यपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणम् सुग्रीवसम्भाषणम् वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननम् गोपीगृहे वर्धनम्
मायापूतन जीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदन कौरवादिहननम् कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितम् श्रीकृष्णलीलामृतम् कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनं बर्हावतंसप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरं सुन्दरम् गोपीनां नयनोत्पलार्चिततनुम् गोगोपसङ्घावृतम् गोविन्दं कलवेणुनादनपरम् दिव्याङ्गभूषं भजे शशङ्खचक्रम् सकिरीटकुण्डलम् सपेतवस्त्रम् शरशीरुहेक्षणम् सहारवक्षःस्थलकौस्तुभं श्रियम् नमामि विष्णुम् शिरसा चतुर्भुजम् त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्ख्यपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यशान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम् आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणं जटायुमरणम् सुग्रीव सम्भाषणम् वाली निर्दलनं समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम् आदौ देवकी गर्भजननम् गोपीगृहे वर्धनम् मायापूतन जीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदन कौरवादिहननम् कुन्तीसुतापालनम्
एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम् कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्री परवेष्टितो विजयते गोपालचूडामणिः फूलेन्दीवरकान्तिमिन्दुवदनं बर्हावतंसप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे शशङ्खचक्रं सकिरीटकुण्डलं सपेतवस्त्रं शरशीरुहेक्षणम् सहारवक्षःस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजम् त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने।